श्रीपादश्रीवल्लभं त्वं सदैव श्री स्पान् पाहि देवादिदेव भावग्राह्य क्लेशहरिन् सुकीर्ते घोरकष्टाद् उद्धरास्मान्नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्रातायोगक्षेमकृतत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोराकष्टात् उद्धरास्मान्नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिक्लेशं तं हराशुत्वदैन्यम् त्रातारं नो वीक्ष जूरते, घोराकष्टात् उद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कूर्वात्रयानुग्रहं पूर्णराते घोरात्कष्टात् उद्धरास्मान् नमस्ते धर्मप्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोराकष्टात् उद्धरास्मान् नमस्ते श्लोकपञ्चकमेतद्य लोकमङ्गलवर्धनं प्रफटे नियो भक्ता श्रीदत्तप्रियो भवेत् श्रीमद्वासुदेवानन्दसरस्वतीयतिविरचितं घोरसङ्कष्टो धरणस्तोत्रं सम्पूर्णम् श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तांस्पान् पाहि देवादिदेव भावग्राह्यक्लेशहरिन् सुकीर्ते नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्रातायोगक्षेमकृतत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोराकष्टात् उद्धरास्मान् नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिक्लेशं तं हराशुत्वदैन्यं त्रातारं नो वीक्ष इशास्तजुर्ते घोराकष्टात् उद्धरास्मान् नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कूर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिम् भावासक्तिं चाखिलानन्दमूर्ते घोरकष्टादुद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्य लोकमङ्गलवर्धनं प्रफटे नियो भक्ता श्रीदत्तप्रियो भवेत् यतिविरचितम् घोरसङ्कष्टो धरणस्तोत्रं सम्पूर्णम् श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तां स्पान् पाहि देवादिदेव भावग्राह्य क्लेशहरिन् सुकीर्ते घोरकष्टाद् उद्धरास्मान्नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्रातायोगक्षेमकृतत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरकष्टात् उद्धरास्मान्नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिक्लेशं तं हराशुत्वदैन्यम् त्रातारं नो वीक्ष ईशास्तजुर्ते घोराकष्टात् उद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कूर्वात्रेयानुग्रहं पूर्णराते घोरात्कष्टात् उद्धरास्मान् नमस्ते प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात्कष्टात् उद्धरास्मान् नमस्ते श्लोकपञ्चकमेतद्य लोकमङ्गलवर्धनं प्रफटे नियो भक्ता श्रीदत्तप्रियो भवेत् श्रीमद्वासुदेवानन्दसरस्वतीयतिविरचितं घोरसङ्कष्टो धरणस्तोत्रं सम्पूर्णम् श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तांस्पान् पाहि देवादिदेव भावग्राह्यक्लेशहरिन् सुकीर्ते नमस्ते त्वं नो माता त्वं पिताप त्राता पिताप्तोऽधिपस्त्वं त्रातायोगक्षेमकृतत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात्कष्टात् उद्धरास्मान् नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिक्लेशं तं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजुर्ते घोरात्कष्टात् नमस्ते। नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कूर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान्नमस्ते प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिम् भावासक्तिं चाखिलानन्दमूर्ते घोरकष्टादुद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्य लोकमङ्गलवर्धनं प्रफटे नियो भक्ता श्रीदत्तप्रियो भवेत् श्रीमद्वासुदेवानन्दसरस्वतीयतिविरचितम् घोरसङ्कष्टो धरणस्तोत्रं सम्पूर्णम् श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तांस्पान् पाहि देवादिदेव भावग्राह्यक्लेशहरिन् सुकीर्ते घोरकष्टाद् उद्धरास्मान्नमस्ते त्वं माता त्वं पिताप्तोऽधिपस्त्वं त्रातायोगक्षेमकृतत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोराकष्टात् उद्धरास्मान्नमस्ते पापं तापं व्याधिमादिं च दैन्यं भीतिक्लेशं तं हराशुत्वदैन्यम् त्रातारं नो वीक्ष जूरते, घोराकष्टात् उद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कूर्वात्रयानुग्रहं पूर्णराते घोरात्कष्टात् उद्धरास्मान् नमस्ते धर्मप्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात्कष्टात् उद्धरास्मान् नमस्ते श्लोकपञ्चकमेतद्योकमङ्गलवर्धनं प्रफटे नियो भक्ता श्रीदत्तप्रियो भवेत् श्रीमद्वासुदेवानन्दसरस्वतीयतिविरचितं घोरसङ्कष्टो धरणस्तोत्रं सम्पूर्णम् श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तांस्पान् पाहि देवादिदेव भावग्राह्यक्लेशहरिन् सुकीर्ते नमस्ते त्वं नो माता त्वं पिताप त्राता पिताप्तोऽधिपस्त्वं त्रातायोगक्षेमकृतत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोराकष्टात् उद्धरास्मान्नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिक्लेशं तं हराशुत्वदैन्यं त्रातारं नो वीक्षिशास्त जुर्ते घोराकष्टात् उद्धरास्मान् नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कूर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान्नमस्ते प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिम् भावासक्तिं चाखिलानन्दमूर्ते घोरकष्टादुद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्य लोकमङ्गलवर्धनं प्रफटे नियो भक्ता श्रीदत्तप्रियो भवेत् श्रीमद्वासुदेवानन्दसरस्वतीयतिविरचितम् धरणसोत्रं सम्पूर्णं श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तांस्पान् पाहि देवादिदेव भावग्राह्यक्लेशहरिन् सुकीर्ते नमस्ते। त्वं नो माता त्वं त्राता योगक्षेमकृतत् त्रातायोगक्षेमकृतत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोरकष्टात् उद्धरास्मान्नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिक्लेशं तं हराशु हराशुत्वदैन्यम् ्रातारं नो वीक्ष इशास्तु जुर्ते घोराकष्टात् उद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कूर्वात्रयानुग्रहं पूर्णराते घोरात्कष्टात् उद्धरास्मान् नमस्ते धर्मप्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात्कष्टात् उद्धरास्मान् नमस्ते श्लोकपञ्चकमेतद्य लोकमङ्गलवर्धनं प्रफटे नियो भक्ता श्रीदत्तप्रियो भवेत् श्रीमद्वासुदेवानन्दसरस्वतीयतिविरचितं घोरसङ्कष्टो धरणस्तोत्रं सम्पूर्णम् श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तांस्पान् पाहि देवादिदेव भावग्राह्यक्लेशहरिन् सुकीर्ते नमस्ते त्वं नो माता त्वं त्राता योगक्षेमकृतत् त्रातायोगक्षेमकृतत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोराकष्टात् उद्धरास्मान् नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिक्लेशं तं हराशुत्वदैन्यं त्रातारं नो वीक्ष इशास्तजुर्ते घोराकष्टात् नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कूर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान्नमस्ते प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिम् भावासक्तिं चाखिलानन्दमूर्ते घोरकष्टादुद्धरास्मान्नमस्ते श्लोकपञ्चकमेतद्य लोकमङ्गलवर्धनं प्रफटे नियो भक्ता श्रीदत्तप्रियो भवेत् श्री यतिविरचितम् घोरसङ्कष्टो धरणस्तोत्रं सम्पूर्णम् श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तां स्पान् पाहि देवादिदेव भावग्राह्य क्लेशहरिन् सुकीर्ते घोरकष्टाद् उद्धरास्मान्नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्रातायोगक्षेमकृतत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोराकष्टात् उद्धरास्मान्नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिक्लेशं तं हराशु हराशुत्वदैन्यम् त्रातारं नो वीक्ष इशास्त जूरते, घोराकष्टात् उद्धरास्मान्नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कुर्वात्रेयानुग्रहं पूर्णराते घोरात्कष्टात् उद्धरास्मान् नमस्ते प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात्कष्टात् उद्धरास्मान् नमस्ते श्लोकपञ्चकमेतद्य लोकमङ्गलवर्धनं प्रफटे नियो भक्ता श्रीदत्तप्रियो भवेत् श्रीमद्वासुदेवानन्दसरस्वतीयतिविरचितं घोरसङ्कष्टो धरणस्तोत्रं सम्पूर्णम् श्रीपादश्रीवल्लभं त्वं सदैव श्रीदत्तांस्पान् पाहि देवादिदेव भावग्राह्यक्लेशहरिन् सुकीर्ते नमस्ते त्वं नो माता त्वं पिताप्तोऽधिपस्त्वं त्रातायोगक्षेमकृतत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोराकष्टात् उद्धरास्मान् नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिक्लेशं तं हराशुत्वदैन्यं त्रातारं नो वीक्ष ईशास्तजुर्ते घोराकष्टात् उद्धरास्मान् नमस्ते नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कूर्वात्रेयानुग्रहं पूर्णराते घोरात् कष्टात् उद्धरास्मान्नमस्ते प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिम् भावासक्तिं चाखिलानन्दमूर्ते घोरकष्टात् नमस्ते श्लोकपञ्चकमेतद्य लोकमङ्गलवर्धनं प्रफटे नियो भक्ता श्रीदत्तप्रियो भवेत् श्री विरचितम् घोरसङ्कष्टो धरणसोत्रं सम्पूर्णम् श्रीपादश्रीवल्लभं त्वं सदैव श्री स्पान् पाहि देवादिदेव भावग्राह्यक्लेशहरिन् सुकीर्ते नमस्ते त्वं नो माता त्वं त्राता पिताप्तोऽधिपस्त्वं त्रातायोगक्षेमकृतत्सद्गुरुस्त्वं त्वं सर्वस्वं नो प्रभो विश्वमूर्ते घोराकष्टात् उद्धरास्मान्नमस्ते पापं तापं व्याधिमाधिं च दैन्यं भीतिक्लेशं तं हराशुत्वदैन्यम् त्रातारं नो वीक्ष इशास्तु जुर्ते घोराकष्टात् नान्यस्त्राता नापि दाता न भर्ता त्वत्तो देवत्वं शरण्योकहर्ता कूर्वात्रयानुग्रहं पूर्णराते घोरात्कष्टात् उद्धरास्मान् नमस्ते धर्मप्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि भुक्तिं च मुक्तिं भावासक्तिं चाखिलानन्दमूर्ते घोरात्कष्टात् उद्धरास्मान् नमस्ते श्लोकपञ्चकमेतद्य लोकमङ्गलवर्धनं प्रफटे नियो भक्ता श्रीदत्तप्रियो भवेत् श्रीमद्वासुदेवानन्दसरस्वतीयतिविरचितं घोरसङ्कष्टो सम्पूर्णम्